ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणामधिपस्य पालनीं प्रजासुवृत्तिं यमयं तवेदितं सवर्णलिङ्गी विदितः समाजजौ युधिष्ठिरं द्वैतवनेव नेचरः असक्तमाराधयतो यथा यथम् असङ्क्तमाराधयतो यथा यथम् असङ्क्तमाराधयतो यथा असक्तमाराधयतो यथा यथम् असक्तमाराधयतो यथा यथम् विभज्य भक्त्या समपक्षपातया विभज्य भक्त्या समपक्षपातया विभज्य भक्त्या समपक्षपातया गुणानुरागादिव सख्यमीयिवान् गुणानुरागादिव सख्यमेयिवान् गुणानुरागादिव सख्यमेयिवान् न बाधतेऽस्य त्रिगुणः परस्परम् न बाधते तस्य न न बाध बाधतेऽस्य त्रिगणः परस्परम् न बाधते स्य त्रिगुणः परस्परं त्रिगणः परस्परम् न बाधते स्य त्रिगणः परस्परम् असक् असक्तम् आराधयतः यथा यथं विभज्य भक्त्या समपक्षपातया गुणानुरागात् इव सख् सख्य सख्यं सख्यम् सख्यं आम्, इ- इ- आ, इ- आम्, सख्यं ईयिवान् ईवान् न बाधते अस्य त्रिगणः परस्परं परः परं परस्परम् परस्परम् आम्, आ, वि आ, ईयिव न बाधते न बाधते कान् न बाधते ईवान् न बाधते न न त्रिगणः कः न बाधते कः न बाधते त्रिगणः न बाधते परस्परं न बाधते परस्परं न बाधते कस्य त्रिगणः कस्य त्रिगणः अस्य त्रिगणः हम्म, आ, कथं भूतस्य कथं भूतस्य आम्, आ, आम्, आ, सक्- आराधयतः हाँ आराधयतः कम आराधयतः कम् आराधयतः असक्तम् आराधयतः हम्म, कया यथा कया असक्तम् आराधयतः यथया समपक्षपातया అది विशेषणं ओके आम्, आम्, विभक्त्या भक्त्या असक्तम् आराधयतः कथं भूतया भक्त्या समपक्षपातया भक्त्या किं असक्तं कृत्वा किं कृत्वा विभज्य हम्म, कं विभज्य यथा यथं कथं विभज्य यथा यथं विभज्य कथं विभज्य तर्हि यथा यथा यथं विभज्य समपक्षपातया भक्त्या असक्तमाराधयतः अस्य त्रिगणः परस्परं न बाधते किमिव सख्यं अह, इ- सख्यं सख्यं हम्म, अ, सख्यम् ईयिवान् इव गुणानुरागात् सख्यम् ईयिवान् इव त्रिगणः त्रिगणः कः इव ईयिवान् इव किमीयिवान् इव सख्यमीयिवान् इव कस्मात् गुणानुरागात् तर्हि कथं भवति यथा यथं विभज्य समपक्षपातया भक्त्या असक्तम् आराधयतः अस्य त्रिगणः गुणानुरागात् सख्यम् ईयिवान् इव परस्परं न बाधते यथा यथं अ, अ, विभज्य
हम्म समपक्षपातया भक्त्या असक्तम् आराधयतः अस्य अस्य त्रिगणः हम्म गुणानुरागात् हम्म सख्यम् ईवानिव हम्म त्रिगणः परस्परं न अ, बाधते। न बाधते। हम्म तर्हि इदानीं पूर्वस्मिन् श्लोके किमुक्तम् इत्युक्तौ अनुजीविनः मित्राणि इव, मित्राणि बन्धूनिव, बन्धून् कृताधिपत्यानिव सः। So therefore he is actually giving everyone a greater importance. तर्हि प्रश्नः भवति, तर्हि तेन त्रिवर्गः बाधितो भवति वा न वा? त्रिवर्गः नाम धर्म अर्थ काम. So if you are giving more importance than it is dharmic, then you are actually crossing dharma. So then how is he able to maintain dharma? Because essentially administration is about trivarga, dharma, artha and kama. It has nothing to do with moksha. तर्हि तर्हि तत्र एवं रूपेण यदि अन्येषां कृते बहु आधिक्येन यदि प्रामुख्यं दीयते, तर्हि तस्य धर्मस्य अर्थस्य कामस्य च भङ्गः भवति वा न वा इति शङ्का. भङ्गः भवति वा न वा इति चेत् तथा नास्ति. यथायथं विभज्य, यथायथं विभज्य नाम विभागः नाम किं? When क्लासिफिकेशन. So हाँ he is dividing things according to dharma, artha and kama. हाँ Samapakshapataya bhaktya. And how is he actually performing duties of dharma, artha and kama? Samapakshapataya. Pakshapatah nama किं भवति? पक्षपातः नाम किं? फेवरिंग वन पार्टी. समपक्षपातः नाम देयर इज नो फेवरिंग ऑफ वन पार्टी. he is considering everything as the same. सर्वं सममेव. तर्हि तादृशया भक्त्या नाम अनुरागेण इत्यभिप्रायः. अनुरागेण सः किम् आराधयतः अस्य नाम ही इज आराधनं नाम त्रिवर्गस्य आराधनं नाम किं? त्रिवर्गस्य साधनीभूतस्य अनुष्ठानं, साधनस्य अनुष्ठानं. त्रिवर्गस्य यत् साधनं तस्य अनुष्ठानमेव आराधनं नाम. तर्हि सः धार्मिकं कार्यम् अधिकं करोति, अर्थसम्बद्धं न्यूनं करोति, कामसम्बद्धं न्यूनं करोति इति किमपि नास्ति. सर्वं समानतया अनुतिष्ठति. तस्मात् त्रिगणः यः अस्ति, त्रिगणः नाम धर्मः अर्थः कामः इति, अस्य यः त्रिगणः धर्मार्थकामाः इति, तत् परस्परं न बाधते. So they are not contradicting, conflicting with each other. परस्परं न बाधते. कथमिव? गुणानुरागात् सख्यम् ईवानिव. As if they have they are having very strong friendship. सख्यं नाम friendship. तदपि कथं? गुणानुरागात्, out of affection, affectionate friendship. So if you have affectionate friendship, you don't actually quarrel. Even if there is something, a bit less also, you will try to reconcile, right? तर्हि तथा अस्य त्रिगणः, दुर्योधनस्य त्रिगणः परस्परं न बाधते. So they are not conflicting with each other. ईवान् इण् गतौ किं? प्राप्तवानिव, प्राप्तवानिव, उपगतवानिव. असक्तम् अकारान्त नपुंसकलिंग असक्त शब्दस्य प्रथमा विभक्ति द्वितीया एकवचनान्तं द्वितीया रूपम् द्वितीया. आराधयतः तकारान्त पुंलिंग आराधयत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं यथा यथम् अव्ययम्. अव्यय विभज्य ल्यबन्त अव्ययं भक्त्या स्वाप्रत्ययान्तम् अव्ययम्. न सारी भक्तिः. इकारान्त. इकारान्त इकारान्त स्त्रीलिंग भक्ति शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं समपक्षपातया आकारान्त स्त्रीलिंग समपक्षपाता शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं गुणानुरागात् आकारान्त पुंलिंग गुणानुराग शब्दस्य पंचमी विभक्ति एकवचनान्तं रूपम् इव अव्ययपदं सख्यं ईकारान्त पुंलिंग सखी शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं
सख्यम सख्यम इज अव्यय किम नपुंसकलिंग नपुंसकलिंग हम्म एप्टी सख्यम सखे सख्यानि ओके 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 अकारान्त नपुंसकलिंग सख्य शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपम् ईवान् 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 धीमान् ओ ओके तकारान्त पुंलिंग ईवत् शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं न अव्ययपदं बाधते बाधते बाध धातुः लटि बाध धातु आत्मनेपदी लटि प्रथम प्रथमपुरुष बाधिते आत्मनेपदी बाधेते बाधन्ते अस्य आम्, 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 मकारान्त पुंलिंग इदं शब्दस्य षष्ठीविभक्ति एकवचनान्तं रूपं त्रिगणः अकारान्त पुंलिंग त्रिगण शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं परस्परम् अव्ययम् अव्यय अव्यय अनन्तरम् अत्र अयं समीचीनः अस्ति धर्मार्थकामाः सममेव सेव्याः यो ह्येकसक्तः स जनो जघन्यः धर्मार्थकामाः सममेव सेव्याः you have to perform consider all the three purusharthas equally पुलि yo hi ekasaktah who is very much interested in only one of these three sa jano jaganyah he is a very you know जघन्यः नाम किं भवति भोः अत्यन्तम् अधमः so he is very bad person समपक्षपातया समापक्षपाता वा समा पक्षेपातः पक्षपातः समपक्षपाता अस्ति I'll see गुणे गुणा गुणैः अनुरागः गुणानुरागः त्रयाणां गणः त्रिगणः once recite this shloka असक्तमाराधयतो यथा यथं विभज्य भक्त्या समपक्षपातया गुणानुरागादिव सख्यमीवान्न बाधते अस्य त्रिगणः परस्परम्